श्रीवृन्दावनविहारन्तं श्रीकृष्णं हृदि चिन्तये। श्रीवच्छिक्षापत्री भाष्ये 19-तमः श्लोकः। तस्य अनुवर्तनभागः तृतीयो वर्गः। तत्रत्यं वाक्यमासीत् न च संघं विना रात्रौ चरितव्यमनापदी एकाकिभिर्न गन्तव्यं तथा क्वापि विनापदम्। एकाकिभिर्न गन्तव्यम् इत्यस्ति खलु। एकाकिना गन्तुम् आदेशं यच्छति खलु श्रीमद्भागवतमित्युक्तं। भागवतवचनमेव उद्धृत्य पुनः तदीयः विरोधः तत्र परिहृतः। पुनरपि अपरं प्रमाणं दर्शयति। 11स्कन्धे चोक्तं संघं न कुर्यात् असतो असतां शिष्णोदरतृपां क्वचित्। ये परम् असज्जनाः के असन्तः इति तदपि वदन्ति। उदरपूरणे एव ये स्थिताः, शिष्ण आशायाः पूरणे एव ये स्थिताः ते असन्तः असाधुजनाः। शिष्णोदरतृपां शिष्णः शिष्णं एवञ्च उदरम् अनयोः एव तृप्तिः इत्येवं रूपेण मन्यन्ते। तादृशाः असज्जनाः। किमर्थमिति चेत् लोकः सर्वोऽपि जैह्व्यौपस्थ्यं भागवतमेव उक्ति अन्यत्र। जैह्व्यौपस्थ्यं जगत्सर्वं जिह्वायाः सम्बन्धी जैह्व्यम् एवञ्च उपस्थायाः सम्बन्धी औपस्थ्यम्। जिह्वा सम्बन्धी आनन्दम् उपस्थ सम्बन्धी आनन्दमेव उद्दिश्य चलति जगत्। तत्रापि कलिकाले तदेव सम्यक् भोक्तव्यं। भोजनादिकम् अन्नपानादिकं रसादिकम् एवञ्च सम्यक् उपस्थसम्बन्धी आनन्दादिकं प्राप्तव्यं। तदेव अन्तिम उद्देशः। तदुद्देशेनैव चरन्ति परमलौकिकाः जनाः कलौ युगे। इति कलियुगस्य स्वरूपम् उपवर्णयति एकत्र श्रीमद्भागवते एव। कलौ सम्पूर्ण जगत् जैह्व्यौपस्थ्यमेव भवति। नाम तत्तृप्तिरेव तृप्तिः इत्येवं रूपेण चिन्तयन्ति इत्यर्थः। तदेव तृप्तिः इत्येवं रूपेण ये चिन्तयन्ति ते शिष्णोदरतृपाः। शिष्णोदरतृपाः असज्जनाः। अतः शिष्णोदरतृपाम् असतां संगं न कुर्यात्। स्पष्टरूपेण उक्ति। असतां संगं न कुर्यात्। असतां संगे सति असद्वार्ता एव भवति। असतां संगे सति सम्मर्दः कोलाहलः कलहः स एव भवति। तत्तृप्तिरेव तृप्तिः। तदवाप्तं चेत् आनन्दः, नावाप्तं चेत् क्रोधः। स्वस्मै न प्राप्तम् अन्यस्मै प्राप्तं तर्हि न सहते। तद्विषये क्रोधं करोति, कलहं करोति। कलहः अन्ततो गत्वा अन्यतरस्य नाशाय भवति। अन्यतरस्य इति किं? द्वयोरपि नाश एव। अतः असताम् एकत्र संगः न भवेत्। कुतः? कलहः भवति। असतौ द्वौ न चरेतात्। किमर्थं? लोकवार्ता एव भवति। तत्र लौकिकविषयिकवार्ता एव भवति।
तदेव अभिप्रायः तत्र। साधवः भागवताः योग्याः भगवच्चिन्तकाः तपस्विनः संघे भवन्ति चेत् परस्परम् आदानप्रदानादिना समूहेन सर्वेषामेव विकासः भवति। सर्वेषां सतां संघेन एव सबका विकास, अन्यथा न भवति। असज्जनाः तत्र भवन्ति चेत् विकासः सर्वेषां न भवति। प्रथमं तु असज्जनस्य तस्य तु विकासः न भवत्येव। तत्संगे ये ये आयान्ति तेषामपि विकासः अवरुद्धः एव भवति। अतः असत्समूहः एव तत्र निषिद्धः। सत्समूहः कथमपि श्रीमद्भागवतवाण्या निषिद्धः भवितुमेव नार्हति। अतः महाराजस्य वाणीविलासः श्रीमद्भागवतानुगुणः एव वर्तते, तद्विरुद्धः नास्ति। तत्र तात्पर्यं शतानन्दमुनिना श्रीमद्भागवतवाणीविलासविरुद्धं वचनं भगवता शिक्षापत्र्यां नोक्तं, तदनुगुणमेव इदं वचनम् इत्येतदेव साधनीयं, तदेव उपपादयति वस्तुस्थित्या इदमेव इति। तस्यानुगस्तमस्यन्धे पतत्यन्धानुगन्धमन्दानुगान्धवत्। तस्यानुगः इति चेत् शिष्णोदरतृपाम् अनुगः, असताम् अनुगः, अनुगच्छति इति अनुगः, अनुसृत्य गच्छति इति अनुगः। तदनुसृत्य यः गच्छति सः अंधे तमसि पतति, तमस्यन्धे पतति। कथं इति चेत् तत्कृते दृष्टान्तं वदति। अन्धानुगान्धवत्, अन्धमनुसृत्य यः अन्धः गच्छति अन्धानुगान्धः, अन्धानुगः, अन्धमनुसृत्य गच्छति इति अन्धानुगः। अन्धानुगः अन्धम् अनुसृत्य यः गच्छति तत्तादृशः यथा पतति तद्वत् अन्धः एव पतति, अतः अन्धानुगः अपि पतति। एवं शिष्णोदरतृपाः पतन्ति, अतः तदनुगाः अपि निरयमेव प्राप्नुवन्ति, पतन्त्येव जीवने पूर्णरूपेण नरकमेव प्राप्नुवन्ति इत्यर्थः। अतः असत्सङ्गः एव तत्र वर्जितः, न तु साधुसङ्घः। साधुसङ्घेनैव भगवदनुभवः अद्भुतरूपेण पूर्णरूपेण वैभवपूर्णः भवति। उत्सवादिषु भागवतानां समूह एव खलु भवति, तदानीमेव खलु भगवतः वैभवपूर्णम् उत्तमम् अनुभवं वयं प्राप्तुं शक्नुमः। ततो दुस्सङ्गमुत्सृज्य सत्सु सज्जेत बुद्धिमान्। तत एव कारणात्, अतः एतस्मादेव कारणात् दुस्सङ्गं सम्पूर्णरूपेण उत्सृज्य परित्यज्य सत्सु संगम, सत्सु सज्जः भवेत्, सत्सु सम्यक् अनुरक्तः भवेत्, सत्पुरुषेष्वेव संगं सम्बन्धं पूर्णरूपेण स्थापयेत्। यः कः? यः बुद्धिमान्, यः धीरः बुद्धिमान् सः सत्सु एव संगं स्थापयति। यतः असत्संगेन स्वयं नष्टः भवति, न केवलं स्वयं नष्टः भवति, परानपि नाशयति असत्संगेन। अतः बुद्धिमान् सत्सु एव संगं कुर्वीत, सज्जेत
संतः एतस्य छिन्दन्ति मनोव्यासङ्गमुक्तिभिः। सत्सु सङ्गः कुर्वीत तेन किं भवति इति चेत् सन्तः यः सङ्गे आगतः तादृशस्य तस्य मनसि विद्यमान विरुद्ध संगादिकं यद्वर्तते, विरुद्ध संगः व्यासंगः, विरुद्ध रूपेण विद्यमान पूर्ण संगादिकम्, एते केचन तु संगम एवं रूपेण स्थापयन्ति तद्विना भवितुमेव न प्रभवन्ति, तादृशानामपि संगम पूर्णरूपेण एते निवारयन्ति के साधवः। अतः स्पष्टयन्ति यत् एतादृशस्य एतस्य मनोव्यासङ्गादिकमपि मोचयन्ति। अतः इमे साधवः मनोव्यासङ्गमुक्तिनः, मुक्तिं कारयन्ति इति मुक्तिनः। मनोव्यासङ्गमुक्तिभिः येभिः एतस्य संगं छिन्दन्ति, नाशयन्ति, एतादृशमुक्तिं कृत्वा संग संबंधादिकं सर्वं परिपूर्णरूपेण परित्याजयित्वा एनम् उत्तमं कुर्वन्ति, पापरहितं कुर्वन्ति। अतः तेषां संघः तु अनिवार्यरूपेण अपेक्षितः। तेषां संघः नास्ति चेत् क्लेशः, सतां संघः न भवति चेत् दुस्संगस्य प्रसक्तिः, सतां संघः पूर्वमेव वर्तते चेत् दुस्संगस्य प्रसक्तिरपि न भवति। अच्छा मित्र नहीं है तो दुर्मित्रों का प्रभाव हो सकता है, अच्छा मित्र पहले ही है तो दुर्मित्राणाम संबंध एव न भवति। मेरे लिए तो अच्छा मित्र है, इसका जरूरत नहीं है, ऐसे दूर आ जाते। सत्संगः वर्तते चेत् दुस्संगस्य प्रसक्तिरपि न भवति। अतएव संगे स्थितिः अनिवार्या, परन्तु सत्संगे स्थितिः अनिवार्या। अतः एकाकिना भाव्यं त्यागिना इत्याकारकं यद्वचनं वर्तते तत् दुस्संगं परित्यज्य एकाकिना भाव्यमिति अर्थः। यदि संग एव सत्संगः नास्ति तदानीम् एकाकिना भवितुमर्हति इत्यर्थः। चालू चालू चालू। संतोनपेक्षा मच्चित्ता, संतोनपेक्षा मच्चित्ता प्रशांताः समदर्शनः निर्ममा निरहंकारा निर्द्वन्द्वा निष्परिग्रहाः। तो ते सन्तः एतस्य असत्सङ्गमपि छिन्दन्ति, नाशयन्ति। असत्सङ्गमेव न, एतस्य व्यासङ्गादिकं नाम विशेष आसक्त्यादिकं संगादिकं दुर्व्यवहारादिकमपि पूर्णरूपेण मूलात् नाशयन्ति। के सन्तः नाशयन्ति? सन्तः के? साधवः के? केवलं काषायवस्त्रधारिणः, शिखा यज्ञोपवीतधारिणः, ऊर्ध्वपुण्ड्रधारिणः, पूजाकर्माणः, एते एव साधवः वा इति चेत् तद्वक्ति साधवः नाम ये अनपेक्षाः, ये मच्चित्ताः, प्रशान्ताः, समदर्शनाः, समदर्शिनः, निर्ममाः, निरहङ्काराः, निर्द्वन्द्वाः, निष्परिग्रहाः ते सन्तः। ये किमपि न अपेक्षन्ते, धनकनकादिकं किमपि न अपेक्षन्ते ते सन्तः। ये मच्चित्ताः ते सन्तः, सर्वदा
मामेव चित्ते धारयन्ति ते सन्तः। नाम परमपुरुषमेव चित्ते धारयन्ति, अन्यद् लौकिकं किमपि कामनाविशेषादिकं न धारयन्ति। विषयस्पृहा एव नास्ति। अत एव हेतोः भगवन्तं धारयन्ति, अतः शान्तः। लौकिकसुखभोगादिविषये एव चित्तं भवति तर्हि शान्तिः न भवति। कदा एतत् प्राप्नोमि, कदा तत् प्राप्नोमि, कदा एतावदा एकत्रितं करोमि इत्येव भवन्ति। अतः ते अशान्ताः भवन्ति। सन्तः साधवस्तु प्रकर्षेण शान्ताः। कुतः? भगवन्तं चित्ते धारयन्ति। अतः चित्ते किमपि लौकिकविषयादिकं नास्ति, केवलं भगवानेव वर्तते, अतः प्रशान्ताः। प्रकर्षेण शान्ताः, अतः किमपि पश्यन्ति चेत् समदृष्ट्या एव पश्यन्ति। उच्चावच दर्शनमेव न भवति। जात्याधारेण वा धनाधारेण वा अन्य किमपि स्थानाद्याधारेण वा न पश्यन्ति। VIP अधिकारिणः अत्र उपवेशयतु, साधवः तत्र उपवेशयतु, एते धनिनः अत्र उपवेशयतु इत्येवं रूपेण न कुर्वन्ति। तेषां दर्शनमेव समानं भवति। सर्वेषां विषये समानबुद्धिः। किमर्थमिति चेत् सर्वेष्वपि अन्तर्यामिरूपेण परमात्मानमेव अनुपश्यन्ति। परमात्मानं विना अन्यं कमपि द्रष्टुं समर्थाः एव न। यतोहि चित्ते अपि तमेव धारयन्ति, अतः तदेव पश्यन्ति। चित्ते यदि धनकनकादिकं धारितं तर्हि बहिः अपि तत् पश्यन्ति। चित्ते तु धारितं परमपुरुषतत्त्वमेव, अतः बहिरपि तदेव पश्यन्ति। अतः तेषां दर्शनमपि समानं भवति। उच्चावचं नीचोच्चभावादिरहिताः समदर्शिनः ते सन्तः। ममत्वरहिताः निर्ममाः। निर्गतं मम इति येषां ते निर्ममाः। निर्गतं ममत्वं, ममत्वा एव नास्ति। मदीयम् इदम् इत्येव नास्ति किमपि, सर्वं तदीयम् इति भावः तेषाम्। एवं सर्वं तदीयम्, अतः अहं मदीयमिति नास्ति, अतः अहंभावः अपि नास्ति। अहंभाव अभावात् अहङ्कारः नास्ति। निर्गतः अहङ्कारः यस्मात् ते निरहङ्काराः। निरहङ्काराः एव सन्तः साधवः। अहङ्काररहिताः सर्वदा चित्ते भगवान् एव, सर्वत्रापि तमेव पश्यन्ति। ममत्वं कुत्रापि नास्ति, तर्हि अहङ्कारः कुत्र आयाति? अहङ्कारोऽपि न भवत्येव। अहङ्काराभावात् द्वन्द्वमपि नास्ति। शीतम् उष्णम् उभयं समानं, सुखं दुःखम् उभयं समानं। मदीयकर्मानुगुणं मत्कृते दुःखं प्राप्तं, मदीयकर्मानुगुणं मत्कृते सुखं प्राप्तं। सुखेन अतिसन्तोषः अपि न भवति, दुःखेन दीनता अपि न भवति तेषां कृते। ये विषयैषिणः वर्तन्ते ते दुःखेन दीनाः भवन्ति, सुखेन अतिसन्तोषिणः भवन्ति। तदुभयं वयं लोके पश्यामः। परन्तु साधवः निर्द्वन्द्वाः, शीतोष्णसुखदुःखादिद्वन्द्वरहिताः। निर्गतं द्वन्द्वं येषां ते निर्द्वन्द्वाः। यस्य सः निर्द्वन्द्वः साधुः सः। निर्गता निर्द्वन्द्वाः निष्परिग्रह। सुखदुःखादि तत्र द्वन्द्वमेव नास्ति, किमपि न कामयन्ते, अहङ्कारोऽपि नास्ति, मम इत्येवं रूपेण किमपि नास्ति। तर्हि किमपि याचनां कुर्वन्ति वा? न कुर्वन्ति। परिग्रहमेव न कुर्वन्ति। कोऽपि यच्छति चेदपि ते न स्वीकुर्वन्ति। किमर्थं? नापेक्षितं। परिग्रह स्वभावः एव अपगच्छति। क्यों? लेके कुछ रखना ही नहीं है, उसके आधार से जीना ही नहीं है। अतः
परिग्रहमपि न कुर्वन्ति निर्गतः परिग्रहः येषां ते निष्परिग्रहाः ते एव साधवः तेषां सङ्घः वर्जितः इत्येवं रूपेण श्रीमद्भागवतं वक्तुं शक्नोति वा तेषां सङ्घः अस्ति चेदेव एतस्य सामान्यस्य मनुष्यस्य उद्धारः तेषां सङ्घं प्राप्नोति चेदेव एषः अपि स्वतः तादृशसाधुगुणयुक्तः भूत्वा भगवन्तम् अनुभोक्तुम् अवाप्तुञ्च योग्यरूपेण मुमुक्षुः भवितुमर्हति अन्यथा तु न अतः साधु सङ्घराहित्येन एतस्य कृते यत् अशान्तिः एव साधु संघ साहित्येनैव एतस्य उद्धारः तदाधारेणैव भगवता एतत् उपपादितम् इत्यर्थः एकाकिना न गन्तव्यं साधुना एकाकिना न गन्तव्यम् एतादृशस्वभावयुक्तेन तेन न गन्तव्यम् किमर्थमिति चेत् परस्परं तद्विषयकवार्तालापादिना तद्गत विश्वासे दार्ढ्यता समायाति सत्सङ्गः विवर्धितो भवति दुस्सङ्गस्य प्रसक्तिरेव नास्ति कश्चित् दुस्सङ्गी समायाति चेदपि सत्सङ्गस्य अस्य प्रभावेन तस्य दुस्सङ्गः एव अपगच्छति इत्यर्थः सन्तोनपेक्षामच्चित्ता प्रशान्ताः समदर्शिनः निर्ममा निरहङ्कारा निर्द्वन्द्वा निष्परिग्रहाः इत्यादि अत एव ईदृश परमहंसप्रवरस्य श्री शुकदेवस्यापि साधुसमागमार्थं श्री भागवताध्ययनं सङ्गच्छते अत एव श्रीमद्भागवताध्ययनं साधुसमागमार्थं सङ्गच्छते सर्वत्रापि साधवः मिलन्ति इत्येवं रूपेण नास्ति साधवः मिलन्ति वा न वा साधुग्रन्थः आश्लिष्टः चेदलं तेनैव साधुसमागमोऽपि भवति नाम साधूनां सर्वेषाञ्च चरित्रादिकम् उत्तमोत्तमरीत्या यत्र उपवर्णितं तत्समागमेनैव साधुसमागमो भवति सत्समागमेनैव सत्सङ्गः जागृतः भवति जागृतेन तत्सङ्गेन सद्ग्रन्थसङ्गेनैव एषः अपि स्वतः निर्व्यसनी भवति मुमुक्षुः अपि भवति अतः वदति परमहंसप्रवरः शुकदेवः सः तु इदानीं नास्ति तस्य समागमः अपेक्षितः चेत् किं कार्यम् इति चेत् श्रीमद्भागवतस्य सङ्गः कार्यः शुकदेवस्यापि साधुसमागमार्थं श्रीभागवताध्ययनं सङ्गच्छते भागवताध्ययनं क्रियते चेत् शुकदेवरूपस्य साधोः अपि समागमः अभवदित्येव अर्थः श्रीरामचन्द्रेण समागमः नाभूत् परन्तु श्रीरामचन्द्र स्वरूप उपवर्णन विषयक श्रीमद् रामायणस्य अध्ययनेनैव श्रीरामसमागमः भवति अतः सत्सङ्गः यथा कथमपि अवाप्तव्यः सतां साधूनां साधुलक्षण भूयिष्ठानां तथा च उक्तम् उग्रश्रवाः तेन उग्रश्रवसा उक्तम् किमुक्तम् हरेर्गुणाक्षिप्तमतिर्भगवान् बादरायणिः
अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः अध्यगात् अधीतवान् विष्णुजनप्रियः विष्णुजनाः प्रियाः यस्य सः विष्णुजनप्रियः व्याख्यानादिप्रसङ्गेन तत्सङ्गतिकामः इति भावः इति श्रीधरस्वामिनो व्याचख्युः। श्रीमद्भागवतं तस्य श्रीधरस्वामिनः व्याख्यानं। श्रीमद्भागवतस्य कृते 32 व्याख्यानानि सद्यः अपि उपलभ्यन्ते। तन्मध्ये श्रीधरस्वामिनां व्याख्यानम् अत्यन्तम् उत्कृष्टं वैष्णवं व्याख्यानं, प्रशस्तं व्याख्यानं। सर्वेपि भागवताः भगवत्प्रियाः तद्व्याख्यानम् अत्यन्तम् अतिशायितरीत्या आलम्ब्य अध्ययनं कुर्वन्ति। तत्तादृशं व्याख्यानं श्रीधरस्वामिनां व्याख्यानं। तत्र एतस्य श्लोक्यस्य व्याख्यानं भवति। हरेर्गुणाक्षिप्तमतिर्भगवान् बादरायणिः अध्यगात् महदाख्यानं नित्यं विष्णुजनप्रियः। विष्णुजनप्रियः विष्णुजनाः नाम वैष्णवाः। वैष्णवाः प्रियाः यस्य सः विष्णुजनप्रियः। विष्णुजनप्रियः सः बादरायणिः नित्यं महदाख्यानम् अध्यगात्। नित्यं प्रतिदिनं अध्ययनमकरोत्, अधीतवान्। किमर्थम् अधीतवान् इति चेत् व्याख्यानप्रसङ्गेन अधीतवान्। वयमपि पूर्णरूपेण कस्यापि ग्रन्थस्य अध्ययनार्थम् अध्ययनं न कुर्मः। यस्य कस्यचित् कृते तद् बोधनीयं चेत् तदर्थम् अध्ययनं कुर्मः। एवं तस्य व्याख्यानं कर्तव्यम् इति दृष्ट्या तस्य अध्ययनं नित्यं करोति स्म। यतोहि श्रीमद्भागवतं नित्यौषधम्। भागवतम् इति ग्रन्थे एव भगवत्सम्बन्धित्वं समायाति। भगवत्सम्बन्धिनः के? भक्ताः। भागवतं नाम भक्तः इत्येव अर्थः। नाम साधुः। साधोः समागमः एव सत्सङ्गः। नाम श्रीमद्भागवतस्य समागमः एव सत्सङ्गः। अतः श्रीमद्भागवतस्य अध्ययनं स्वयं ग्रन्थस्य आरचनं करोति चेदपि तद् व्याख्याननिमित्तेनापि पुनः तस्यैव अध्ययनं करोति। तदपि कथं? नित्यम्। अन्यदपि एकं वचनं वर्तते। श्रीमद्भागवतस्य अध्ययन अनन्तरमेव बादरायणस्य कृते अपि स्वकीय ज्ञाने परिपूर्णतायाः भावः आगतः। यावत्पर्यन्तं श्रीमद्भागवतम् 18 पुराणानां मध्ये अन्तिम अवसरे न निःसृतं तावत्पर्यन्तं तत्कृते उपशान्तिरपि नासीत्। भागवतमभूत् तर्हि सत्सङ्गः अभूत्, साधुजनसमागमः अभूत्। शुकदेवसदृशानां समागमः तद्ग्रन्थद्वारा एव भवति। अस्मत्कृते एव एवं चेत् तेषां कृते किमुत?
अतः व्याख्यानादिव्याजेन प्रसंगेनापि तत्संगति कामः तस्य संगतिः संबन्धः संगति कामः इति भावः इदानीमपि भवन्ति खलु वचनामृतं कस्य यस्मै कस्मैचित् बोधनीयमिति दृष्ट्या वा तद् वचनामृतस्य संगतिं कामयन्ते इच्छन्ति साधवः अतः तल्लीनाः भवन्ति एवमत्रापि भगवान् बादरायणिः साक्षात् सः अपि व्याख्यानप्रसङ्गेन तत्सङ्गतिं कामयमानः संगतिम् इच्छुकः आसीत् अभिलषमाणः आसीत् इति पश्यन्तु व्याख्यानादिप्रसङ्गेन तत्सङ्गतिकामः इति भावः इति श्रीधरस्वामिनो व्याख्यानं तत्र तत्कृते कथं स एव खलु व्यलिखत् यद् व्याख्यानादिप्रसङ्गेन तस्य व्याख्यानं करोमि अन्येषां पुराणानां व्याख्यानं मास्तु नाम अन्तिमरूपेण विद्यमान श्रीमद्भागवतस्य व्याख्यानं करोमि भागवतव्याख्यानस्य व्याजेन साधुसमागमं भागवतसमागमं शुकदेवसदृशानां तत्तादृशानां चरित्र उपवर्णनद्वारा तत्समागमम् इच्छति स्म इदानीमपि अत एव साधवः श्रीमद्भागवतस्य व्याख्यानम् इच्छन्ति अत एव भागवतकथावार्ता वारं वारं कुर्वन्ति सप्ताहादनन्तरं पुनः सप्ताहमारभन्ते ग्रामात् ग्रामान्तरम् अटन्तः तत्र तत्र तद्वातावरण अनुकूलं निवासादिकमपि कुर्वन्तः तद्व्याख्यानं कुर्वन्तः एव जीवनं कालं यापयन्ति भागवतसङ्गतिं कामयमानाः अन्यत् किमपि नापेक्षितं तेषां कृते केवलं भागवतसम्बन्धः अपेक्षितः भागवतव्याजेन शुकदेवादिसदृशानां सम्बन्धः तद्व्याजेन अन्यः कोऽपि श्रीमद्भागवतरूपेण विद्यमानः भागवतः समायाति तत्समागमः अपि तत्रैव भवति हरिभक्तानां समागमो भवति इत्येवं रूपेण चिन्त्यमानः एव वारं वारं सर्वत्रापि सार्वकालिकरूपेण सततं प्रतिदिनं प्रत्यहम् अनिशं कथावार्तादिकं तदेव कुर्वन् भवति प्रातः एकः सप्ताहः सायं समये एकः सप्ताहः कथा मध्याह्ने कदाचित् भवितुं नार्हति सर्वे तु विरलाः तदापि तत्रापि अस्ति एतादृशे काले तु न एतस्मिन् ग्रामे प्रातः कुर्मः तस्मिन् प्रान्ते पुनः सायं समये कुर्मः इति एवमपि साधुसमागमं श्रीमद्भागवतसमागमेव वाञ्छन्ति विष्णुजनप्रियाः तत्साधुभिरपि साधुसंगो अवश्यमेव कर्तव्यं तस्मात् साधुभिरपि साधुसंगः अवश्यमेव कर्तव्यः साधूनां कृते साधुसंगः किमर्थं चलति इति वक्तुं शक्यते साधवः अपि साधुसंगमेव इच्छन्ति साधवः अपि भागवताः अपि भागवतसंगमेव वाञ्छन्ति भागवतस्य कर्ता एव भागवतसंगं वाञ्छति एवं चेत् भागवतम् अधीयानः भागवतस्य सम्बन्धं नेच्छति वा साधुस्वरूपमेव धार्यमाणः साधूनां समागमं न इच्छति वा इसलिए ना ત્યાં ધામથી સાધુઓ આવે છે સંતો આવે છે એટલે માટે મને ત્યાં પહોંચવું જરૂર છે એવું કરીને તો જાય છે ત્યાં
साधवः साधुसमागमं वाञ्छन्तः साधुवृन्दं प्राप्नुवन्ति परस्परं दण्डवत् प्रणामादिकं कुर्वन्तः आलिङ्गादिकं कुर्वन्तः भगवत्कथावार्तादि विषयकं चिन्तनादिकं कुर्वन्तः कथयन्तः तत्रत्य सत्सङ्गः एतादृशः अत्रत्य सत्सङ्गः एतादृशः तत्र एवं चलति अत्र श्रीवचनामृतं चलति अत्र सत्सङ्गीजीवनं चलति तत्र श्रीमद्भागवतं चलति अत्र विष्णुपुराणं चलति इत्येवं रूपेण तत्र तु वेदवाणीविलासः चलति अत्र तु एतस्य ग्रन्थस्य प्रकाशनं चलति अत्र एवं रूपेण वार्तालापादिकं सत्सङ्गादिकं कुर्वन्तः एव कालं यापयन्ति तद्वाञ्छन्ति तदर्थमायान्ति इत्यर्थः साधवः नहि तत्र न सन्ति इति चेत् किमर्थम् आयान्ति सत्सङ्गिनः वर्तन्ते इति खलु समायान्ति भवति इत्यादिना तस्य तुलयामः लवेनापि श्रीधर स्वामी तुलयामः तत्संगति कामाः श्रीधर स्वामी ने कहा अच्छा तुलयामलवेनापि इत्यादिना तस्य अतिदुर्लभत्वोक्तेश्च तुलयामलवेनापि सर्वत्र पूर्णरूपेण भागवत सम्बन्धः सम्प्राप्तो भवति इत्यपि न तत् तावन्तः आयान्ति तन्मध्ये केचन भागवतः न भवेयुः वा इतना साधु आते हैं तो थोड़ा कुछ तो अच्छे साधु होंगे उनका तो संबंध मिल जाएगा थोड़ा कुछ उनका संबंध से हमारा भला थई जाए लवेनापि तुलयामः लवः अल्पः अल्प साधु संबंधेनापि स्वात्मानं तुलयामः नाम किंचित् अधिकं भावयामः नाम किंचित् उत्कर्षं प्राप्नुमः थोड़ा कुछ उनका संबंध से हमारा थोड़ा बढ़ जाए इसलिए आते हैं लवेनापि तुलयामः इति नाम साधु संबंधः अति दुर्लभः बहुत्र गच्छामः चेदपि संबंधः प्राप्यते इति न कदाचित् वयमेव त्वरया भवामः शीघ्रं गत्वा निर्गच्छामः वयमेव साधवः अति सन्निकृष्टाः भवामः चेदपि तैः सह वार्तालापं कर्तुं न शक्नुमः किमपि कार्यान्तरम् आयाति बहवः साधवः आयान्ति सर्वेषां कृते दण्डवत् प्रणामादिकमपि कर्तुं न शक्नुमः वार्तालापादिकमपि न शक्यते केचन केषाञ्चित् दर्शनं तु दूरतः कुर्मः इदानीन्तने काले तु केषाञ्चित् दर्शनं तत्र चित्रपटे कुर्मः यतोहि स्टेज् एव 300 मीटर् एतस्मिन् कोणे सः अस्ति तत् कोणे सः अस्ति मेलनमपि अशक्यं कार्यक्रमान्ते सः मध्ये एव निर्गच्छति एषः अन्यत्र गच्छति तर्हि कुत्र द्रष्टव्यं LED स्क्रीन् मध्ये द्रष्टव्यं तदेव अभूत् मत्कृते साक्षात् नीलकण्ठस्वामिनः आगताः तेषां प्रवचनमासीत् तैः सह मेलनं कर्तव्यम् इत्यपि मम मनसि आसीत् परन्तु अन्तपर्यन्तं तत् मेलनं नाभूदेव सर्वथा नाभूत् परन्तु तदीयवाणीविलासः श्रुतः तदीयः भावः कीदृशो वर्तते इत्यवगतः तदीयं गानं कियत् उत्कृष्टमासीत् एकस्य साधोः महाराजविषयकं गीतं तद्गीतं स्वयं पूर्णरूपेण कंठस्थं कृत्वा स्वकीय अनुष्ठाने स्थापयति एतत् उत्कृष्टमेव तत् श्रुत्वा मया एकवारं तस्य मेलनं कर्तव्यमिति चिन्तितं परन्तु नाभूत् किं कर्तुं शक्नुमः तदानीं दूरतः एव दर्शनमभूत् अतः वदति साधूनां समागमः दुर्लभः
तुलयाम पश्यतु तुलयाम लवेनापि लवेनापि तुलयामः यद्यपि तस्य दर्शनं नाभूत् साक्षात् वार्तालापो न जातः तथापि एकस्यां वेदिकायाम् उपस्थितिः अभूत् खलु तेन तत्सम्बन्धः प्राप्तः एवम् इत्यादिना तस्य अतिदुर्लभत्वोक्तेः नाम साधु समागमः अतिदुर्लभः तद्वदन्ति यदा तु क्वचित् कालवैषम्यात् साधुसंयोगो न भवेत् तदा तु असत्सङ्गापेक्षया एकाकिभिर्विचरितव्यमिति तत्त्वम् यदि साधुसमागमः न भवति तर्हि एकाकिना गन्तव्यमिति उक्तं खलु तस्य को अभिप्रायः श्रीमद्भागवतवचनमेव तदपि त्यागिना एकाकिना गन्तव्यम् इत्यस्ति परन्तु महाराजः एकाकिभिर्न गन्तव्यम् इति वक्ति श्रीमद्भागवतस्य एकाकिभिर्न गन्तव्यम् इत्येतत् स्पष्टवचनं वा अथवा एकाकिना गन्तव्यम् इत्येतदेव स्पष्टवचनं वा इत्यस्य भावं स्पष्टयन्ति अन्ते इदम् उपसंहारवचनं यदा क्वचित् कालवैषम्यात् देशवैषम्यात् इदानीन्तनः कालः कलियुगः विषमः कालः देशोऽपि विषमः तदानीं साधुसंयोगो यदि न भवेत् साधु कालवैषम्यात् साधवः एव योग्याः न लभन्ते विश्वासः एव न भवति किं तेन सह सत्सङ्गः भवति उत दुस्सङ्गः भवति तदानीन्तने समये एकाकिना गन्तव्यम् सज्जनानाम् उपलब्धिरस्ति चेत् सः दुर्लभः अतिदुर्लभः अतः कथमपि न परित्याज्यः सः अवाप्तव्यः एव तद्योग्यमेव अत्र तु विशिष्टरूपेण एकाकिना न गन्तव्यं साधुना इत्युक्तं साधुना अन्येन साधुना सहैव गन्तव्यम् इत्यभिप्रायः यदि एषः साधुः उक्तलक्षणविशिष्टः किमिति लक्षणमस्ति खलु अत्रैव निर्ममः निरहङ्कारः मच्चित्तः अनपेक्षः समदर्शनः निष्परिग्रहः इत्येवं रूपेण विद्यमानः साधुः वर्तते सः अन्येन तादृशलक्षणविशिष्टेन तेन सहैव गन्तव्यम् किमर्थमिति चेत् तत्सम्बन्धेन स्वकीयगुणे उत्कर्षः भवति साधुगुणे साधुलक्षणे एवं स्वकीयसाधुलक्षणेन तस्मिन्नपि उत्कर्षः भवति साधुलक्षणे उत्कर्षः भवति निष्परिग्रहादि विषये किञ्चित् न्यूनता अस्ति चेत् एतस्य सम्बन्धेन तस्मिन् गुणपोषणं भवति निर्ममत्वबुद्धौ एतस्मिन् किञ्चित् क्षीणता अस्ति चेत् तत्सम्बन्धेन एतस्मिन् पोषणं भवति अतः महाराजेन एकाकिभिर्न गन्तव्यम् इति एकाकिना गमनस्य निषेधः एव कृतः अतः इदं वचनं श्रीमद्भागवतविरुद्धं वचनं नास्ति तदनुगुणमेव श्रीमद्भागवतस्यापि अभिप्रायः एतादृशः एव इति शतानन्दमुनयः व्याख्यानावसरे स्पष्टयन्ति इत्यभिप्रायः न च सङ्गं विना रात्रौ चलितव्यमनापदि एकाकिभिर्न गन्तव्यं तथा क्वापि विना पदम्